श्री परमात्मने नमः अथ षोडशोध्याय दैवासुर संपद्विभाग योगः श्री भगवानुवाच अभयं सत्व संशुद्धिः ज्ञानयोगव्यवस्थितिः दानंदमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यम क्रोधः त्याग मार्दवम् रीरचापलम् तेजः क्षमाद्धृतिशौचम् अद्रोहो नाति मानिता भवन्ति सम्पदन दैवी अभिजातस्य भारत दंभो दर्पोभिमानश्च क्रोधः पारुष्यमेवच अज्ञानञ्चाभिजातस्य पार्थ सम्पदमासुरीम् दैवीसम्पद्विमोक्षाय निबन्धायासुरीमता माशु च सम्पदन् दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरम् पार्थमे शृणु प्रवृत्तिञ्च निवृत्तिञ्च जनानाविदुरासुराः न शौचन्नापि चाचारः न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत्कामहैतुकम् दृष्टिमवष्टभ्य नष्टात्मानोल्पबुद्धयः नष्टात्मनोल्पबुद्धयः प्रभवन्त्यग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं प्रवर्तन्ते शुचिव्रता ह, चिंता कामोपभोगपरमाः एतावदिति निश्चिताः ह, कामक्रोधपरायणाः मभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमम् प्राप्स्ये मनोरथम् इदमस्तिदमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः आर... हनिष्ये चापरानपि ईश्वरोऽहमहं हम भोगी सिद्धोऽहं बलवान् सुखी आढ्यो आढ्योभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्

दंभेना विधिपूर्वकं अहंकारं बलं दर्पं कामं क्रोधं च संशिताः मामात्म परदेहेषु प्रद्विशन्तोभ्यसूयकाः दानहं क्रूरान् संसारेषु नरादमान् क्षिपां यजस्रमशुभान् आसुरिष्वेव योनिषुपन्नाः योनि मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यध्वमा त्रिविधन्नरकस्येदम् द्वारन्नाशनमात्मनः कामः क्रोधस्तथा लोभः तस्मादेतत्र यन्त्यजेत् एतैर्विमुक्तः कौन्तेयस्त्रिमोद्वारैस्त्रिभिर्नरः आचारत्यात्मनः श्रेयः ततो यातिपराङ्गतिं यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सिद्धिमवाप्नोति न स सु न नसु, सुखं न सुखं न पराङ्गतिं तस्माच्छास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविदहानोक्तम् कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोध्याय ओम श्री परमात्मने नमः अथ सप्तदशोध्याय श्रद्धात्रय विभाग योग अर्जुन उवाच ये शास्त्र विधि यजन्ते श्रद्धयान्विताः तेषा निष्टातु का कृष्ण सत्वमा हो रजस्तमः त्रिविधा भवति श्रद्धा देहिनां सस्वभावा सात्विकी राजसी चैव तामसी चेतितां श्रणु सत्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धा मयोयम पुरुषः यो यच्छ्रद्धस्स एव यजन्ते सात्विका देवान् यक्ष रक्षांसि राजसाः प्रेतान् चान्ये यजन्ते तामसा अशास्त्रविहितं घोरं तप्यन्ते एतपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः माञ्चैवान्तः शरीरस्थं ध्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति तेषाम् भेदमिमं शृणु आयुःसत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्यास्निग्धास्थिरा स्थिरा हृद्याः आहारात्विकप्रियाः कट्वं ललवनात्युष्णतीक्ष्णरूक्षविदाहिनः आहाराजसस्येष्ठाः दुःखशोकामयप्रदाः यातयामङ्गतरसं पूतिपर्युषितञ्च यत् उच्छिष्टमपि चामेध्यं भोजनन्तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्टो युज्यते यष्टव्यमेवेति मनः समाधाय ससात्विकः अभिसन्धाय तु फलम् दम्भार्थमपि चैव यत् इज्यते भरतश्रेष्ठ श्रेष्ठ तैयज्ञौ विद्धिराजसं विधिहीनम सृष्टान्नं मन्त्रहीनमदक्षिणम् श्रद्धा वि वी, श्रद्धा तामसं परिचक्षते देवद्विजगुरुप्राज्ञपूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते अनुद्वेगकरौ वाक्यं सत्यं प्रियहितञ्च यत् स्वाध्यायाभ्यसनञ्चैव वाङ्मयन्तप उच्यते मनःप्रसादसौम्यत्वम् मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तम् तपस्तत्त्रिविधन्नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकम् परिचक्षते सत्कारमानपूजार्थम् तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तम् राजसञ्चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थवा तत्तामसमुदाहृतं दातव्यमिति यद्दानम् दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टम् तद्दानं राजसंस्मृतम् अदेशकाले यद्दानं। अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ओ तत्सदिति श्री ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधस्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय हलैयज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत्प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्धः यज्ञे तपसिदाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयम् सदित्येवाभिधीयते अश्रद्धयाहुतं तपस्तप्तं कृतं कृतञ्च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रय विभाग योगो नाम सप्तदशो अध्यायः ओम श्री परमात्मने नमः अथ अष्टादशो अध्यायः मोक्ष संन्यास योगः अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषि केश पृथक् श्रीभगवानुवाच काम्यानां कर्मणान्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागम् प्राहुस्त्यागौ विचक्षणाः त्याज्यं दोषवदित्येके कर्मप्राहुर्मणिषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषौ व्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपः कर्म न त्याजङ्कार्यमेव तत् यज्ञोदानन्तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभया त्यजेत् सकृत्वा राजसन्त्यागम् नैव कार्यमित्येव यत्कर्म नियतम् क्रियतेऽर्जुन सङ्गम् त्यक्त्वा फलम् चैव सत्यागः मतः न कर्म कुशलेनानुषजते त्यागी सत्त्वसमाविष्ठः मेधाविच्छिन्नसंशयः न हि देहभृता शक्यम् त्यक्तुम् कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टम् मिश्रम् च त्रिविधम् कर्मणः फलम् भवत्यत्यागिनाम् प्रेत्य न तु सन्न्यासिनाम् क्वचित् पञ्चैतानि महाबाहो कारणानि निबोद्ध मे साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणञ्च पृथग्विधम् विविधाश्च पृथक् चेष्टाः दैवम् चैवात्र पञ्चमम् शरीरवाङ्मनोभिर्यत् कर्म प्रारभते नरः न्यायौ वा विपरीतौ वा हेतवः तत्रैवं सति कर्तारम् आत्मानम् केवलं तु यः पश्यत्यकृतबुद्धित्वात् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमाल्लोकान् न हन्ति न निबध्यते ज्ञानम् परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म, कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि सर्वभूतेषु येनैकम् भावमव्ययमीक्षते अविभक्तौ विभक्तेषु तज्ज्ञानौ विद्धिसात्विकम् पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानौ विद्धिराजसं यत्तु कृत्स्नवदेकस्मिन् कार्ये सत्तमहैतुकम् अतत्त्वार्थवदल्पञ्च तत्तामसमुदाहृतम् नियतं सङ्गरहितं अरागद्वेषतः कृतम् अफलप्रेप्सु यत्तत् यत्त सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदाहृतं अनुबन्धं क्षयं हिंसाम् अनपेक्ष च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो न हौवादि धृत्युश् धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्म फल प्रेप्सु लुब्धो हिंसात्मको शुचि हर्ष शोकान्वित कर्ता राजस परिकीर्ति अयुक्त प्राकृतस्तब्ध शठो नैष्कृति कोलस विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदं धृतेश्चैव गुणतस्त्रिविधं श्रुणु प्रोच्यमानमशेषेण पृथक्त्वेन धनंजय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भया भये बंधं मोक्षं च या बुद्धिस्सा पार्थ सात्विकी यया धर्ममधर्मं चाकार्य अयथावत्प्रजानाति बुद्धिस्सा पार्थराजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीतांश्च बुद्धिस्सा पाथरा तमसी धृतिया यारयते मन प्राणेन्द्रियोगे न व्यचारिण्याति पाथसात्त्क यया तो धर्म काम धृतिया प्रसङ्गेन फलाकाङ्क्षी धृतिस्सा पार्थराजसी यया स्वप्नं भयं शोकम् विषादं मदमेव च न विमुञ्चति दुर्मेधाः धृतिस्सा पार्थतामसी सुखं त्विदानीं त्रिविधम् शृणु मे भरतर्षभ सुखन्त्विदानीं त्रिविधम् शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तञ्च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रिय विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतम् यदग्रे चानुबन्धे च सुखं मोहनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतम् न तदस्ति पृथिव्या वा दिवि देवेषु वा पुनः सत्वं प्रकृतिजैर्मुक्तम् यदेभिः स्यात्रिभिर्गुणैः ब्राह्मणक्षत्रियविशां शूद्राणाञ्च कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः शमोदमस्तपशौचं क्षान्तिरार्जवमेव च ज्ञानौ विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजोद्धृतिर्दाक्ष्यम् युद्धे चाप्यपलायनं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजम् कृषिगौरक्ष्यवाणिज्यं वाणिज्यम् परिचर्यात्मकं कर्म शूद्रस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः स्वकर्म निरतः यथा विन्दति तच्छृणु यतः प्रवृत्तिर्भूतानां येन सर्वमिदन्ततं स्वकर्मणा तमर्थमभ्यर्च्य सिद्धिर्विन्दति मानवः श्रेयान्स्वधर्मो विगुणः परधर्मा स्वनुष्ठितात् कर्म कुर्वन्नाप्नोति किल्बिषम् सहजं कर्म कौन्तेय सदोषमपि दोषमपि न त्यजेत् सर्वारम्भाहि दोषेण धूमेनाग्निर्रिवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमाम् सन्न्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोद्ध मे समासेनैव कौन्तेय निष्ठाज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः धृत्यात्माननियम्य च रागद्वेषौ व्युदस्य च विविक्तसेवी लघ्वाशी यतवक्कायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं कामं क्रोधं परिग्रहः विमुच्यविर् विमुच्य निर्मम शान्तः ब्रह्म भूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिर्लभते पराम् भक्त्या मामभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मान्तत्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतम् पदमव्ययम् चेतसा सर्वकर्माणि मयि मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात्तरिष्यसि अथ चेत्त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मित् प्रकृतिस्त्वानि प्रकृतिस्त्वान्नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुम् नेच्छसि यन्मोहात् करिष्यस्यवशोपितत् ईश्वरः हृद्धेशेऽर्जुन तिष्ठति ब्राह्मयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमवचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते हि तं मन्मना भवमद्भक्तः नमस्कुरु वैश्यसि सत्यन्ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरण व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि शुचः इदं न भक्ताय कदाचन न चाशुश्रूषवे वाच्यम् न च मा योग्यसूयति यमं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामेवैशित्यसंशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते च य इमम् धर्मं सं धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतच्छ्रुतम् पार्थ त्वयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहः प्रणष्टस्थे धनञ्जय अर्जुन उवाच नष्ठो मोहस्मृतिर्लब्धा त्वत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्येव च नन्तव सञ्जय उवाच इत्यहौवासुदेवस्य पार्थस्य च महात्मनः संवाद संवा संवादमिममश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादाच्छ्रुतवान् एतद्गुह्यमहं परं योगै योगेश्वरा कृष्णात् साक्षात्कथयतस्वयम् राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत् योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानीतिर्मतिर्मम ओम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः